पंचमोनुवाकः हरः ओम नमो भगवते रुद्राय हरः च क्षेम्याय च नमः पूर्व्याय च खल्याय च नमः श्लोक्याय च वसुन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च परिश्रवाय च इंद्रस्य मे तुष्ट्वा च मा इंद्रस्य मे धाता च मा इंद्रस्य मे विष्णुश्च मा इंद्रस्य मे अश्विनो च मा इंद्रस्य मे मरुतश्च मा इंद्रस्य मे विश्वे च मे देवा इंद्रस्य मे पृथ्वी च मा इंद्रस्य मे अंतरिक्षं च मा विश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मा ऋतुगृहाश्च मे अतिगृहाश्च मा इंद्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मा आदित्यशृंगाय च वृषभदये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिके